अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपतान् गृहाश्रमे गुरोर्गिरा काननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमो भवन् पुनर्ददौ भवन्नामयुते सुते रतिं समृत्युकाले यमराजकिङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भिया पुरामनाक्वत् स्मृतिवासना बलोज्जुहाव नारायणनामकं सुतं दुराशयस्यापि तदा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीयपार्षदाश्चतुर्भुजाः पीतपटा मनोहराः अमुं च सम्पास्य विकर्षतो भटान् विमुञ्चतेत्यारुरुदुर्बलादमे निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशामिति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीमिति प्रभो त्वत्पुरुषा बभाषिरे अनेन भो जन्मसहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेरिति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्य गौगान् महिमास्य तादृशः यथाग्निरेदांसि यतौषधं गतानिति प्रभो त्वत्पुरुषा बभाषिरे इतीरितैर्याम्यभटैरपाश्रिते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदनशङ्कितो यमस्त्वदङ्घ्रि भक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुश्चकैः सदेव वातालयनाथ पाहि मां श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोटानिकर भगवति अम्मये शरणं नारायण अखिलगुरो भगवन् नमस्ते।